प्रलयस्त्वमेवायं न संशयः सर्वदेवाग्र पूज्योऽयं शेषे त्वं च महेश्वरः आदावन्ते भवानेव पूज्यो देवो महेश्वरः सर्वदेव गणस्याय मधिपो भुन्म महाभुज भवतोऽपि गणाये तु तेषाम्प्यधिपो भव तस्माद्गणाधिपो स्त्वेष गजास्य त्वात् गजाननः इन्द्रं जित्वा गजं हत्वा भग्नदन्तं शिरोयतः नन्दी चाद्भूतकर्मासौ ददौ तेनैकदन्तकः हेरम्बैति नामास्य बीजरूपं सदास्तुः लम्बोदरस्तुन्दिलत्वा नाम्ना पुत्रोऽस्तु ते शिव अस्य स्मरणमात्रेण सर्वे विघ्ना भयं ययुः विघ्नेशोय मतो नाम्ना तव पुत्रोऽस्तु शङ्कर यात्रायां सत्क्रियारम्भे यः स्मरेत् च गणाधिपं तस्य यात्राफलं सिद्ध्ये दारब्धस्यान्तदर्शनम् सर्वमङ्गलकार्येषु पूजनीयो गणाधिपः गणेशे पूजिते देवा पूजिता कार्य साधकाः शम्भो तवायं तनयस्त्वमेवायं न संशयः सर्वदेवाग्र पूज्योऽयं शेषे त्वं च महेश्वरः आदावन्ते भवानेव पूज्यो देवो महेश्वरः सर्वदेव गणस्याय मधिपो भुन्म महाभुज भवतोऽपि गणाये तु तेषाम्प्यधिपो भव तस्माद्गणाधिपो स्त्वेष गजास्य त्वात् गजाननः इन्द्रं जित्वा गजं हत्वा भग्नदन्तं शिरोयतः नन्दी चाद्भूतकर्मासौ ददौ तेनैकदन्त
तकः हेरम्बैति नामास्य बीजरूपं सदास्तुः लम्बोदरस्तुन्दिलत्वा नाम्ना पुत्रोस्तु ते शिव अस्य स्मरणमात्रेण सर्वे विघ्ना भयं ययुः विघ्नेशोय मतो नाम्ना तव पुत्रोस्तु शंकर यात्रायां सत्क्रियारंभे यः स्मरेच गणाधिपं तस्य यात्राफलं सिद्धये दारब्धस्यान्तदर्शनम् सर्वमङ्गलकार्येषु पूजनीयो गणाधिपः गणेशे पूजिते देवा पूजिता कार्य साधका इति श्री ब्रह्माकृतं श्री गणेशस्तोत्रं संपूर्णम्। शंभो तवायं तनयस्त्वमेवायं न संशयः सर्वदेवाग्र पूज्योयं शेषे त्वं च महेश्वरः आदावन्ते भवानेव पूज्यो देवो महेश्वरः सर्वदेव गणस्याय मधिपो भुन्म महाभुज भवतोपि गणाये तु तेषाम्प्यधिपो भव तस्माद् गणाधिपो स्त्वेष गजास्य त्वात् गजाननः इन्द्रं जित्वा गजं हत्वा भग्नदन्तं शिरोयतः नन्दी चाद्भूतकर्मासौ ददौ तेनैकदन्तकः हेरम्बैति नामास्य बीजरूपं सदास्तुः लम्बोदरस्तुन्दिलत्वा नाम्ना पुत्रोस्तु ते शिव अस्य स्मरणमात्रेण सर्वे विघ्ना भयं ययुः विघ्नेशोय मतो नाम्ना तव पुत्रोस्तु शंकर यात्रायां सत्क्रियारंभे यः स्मरेच
गणाधिपम् तस्य यात्राफलम् सिद्ध्ये दारब्धस्यान्तदर्शनम्। सर्वमङ्गलकार्येषु पूजनीयो गणाधिपः गणेशे पूजिते देवा पूजिता कार्य साधकाः। शम्भो तवायं तनयस्त्वमेवायं न संशयः सर्वदेवाग्र पूज्योऽयं शेषे त्वं च महेश्वरः। आदावन्ते भवानेव पूज्यो देवो महेश्वरः सर्वदेव गणस्याय मधिपो भुन्म महाभुज। भवतोऽपि गणाये तु तेषां प्यधीपो भव तस्माद् गणाधिपो स्त्वेष गजास्य त्वात् गजाननः। इन्द्रं जित्वा गजं हत्वा भग्नदन्तं शिरोयतः नन्दी चाद्भूतकर्मासौ ददौ तेनैकदन्तकः। हेरम्बैति नामास्य बीजरूपं सदास्तुः लम्बोदरस्तुन्दिलत्वा नाम्ना पुत्रोऽस्तु ते शिव। अस्य स्मरणमात्रेण सर्वे विघ्ना भयं ययुः विघ्नेशोय मतो नाम्ना तव पुत्रोऽस्तु शङ्कर। यात्रायां सत्क्रियारम्भे यः स्मरेत् च गणाधिपम् तस्य यात्राफलं सिद्ध्ये दारब्धस्यान्तदर्शनम्। सर्वमङ्गलकार्येषु पूजनीयो गणाधिपः गणेशे पूजिते देवा पूजिता कार्य साधकाः। इति श्री ब्रह्माकृतं श्रीगणेशस्तोत्रम् सम्पूर्णं। शम्भो तवायं तनयस्त्वमेवायं न संशयः सर्वदेवाग्र पूज्योऽयं शेषे त्वं च महेश्वरः।
पदावन्ते भवानेव पूज्यो देवो महेश्वरः सर्वदेव गणस्याय मधिपो भुन्म महाभुज। भवतोऽपि गणाये तु तेषां प्यधीपो भव तस्माद् गणाधिपो स्त्वेष गजास्य त्वात् गजाननः। इन्द्रं जित्वा गजं हत्वा भग्नदन्तं शिरोयतः नन्दी चाद्भूतकर्मासौ ददौ तेनैकदन्तकः। हेरम्बैति नामास्य बीजरूपं सदास्तुः लम्बोदरस्तुन्दिलत्वा नाम्ना पुत्रोऽस्तु ते शिव। अस्य स्मरणमात्रेण सर्वे विघ्ना भयं ययुः विघ्नेशोय मतो नाम्ना तव पुत्रोऽस्तु शङ्कर। यात्रायां सत्क्रियारम्भे यः स्मरेच्च गणाधिपं तस्य यात्राफलं सिद्ध्ये दारब्धस्यान्तदर्शनम्। सर्वमङ्गलकार्येषु पूजनीयो गणाधिपः गणेशे पूजिते देवा पूजिता कार्य साधका। शम्भो तवायं तनयस्त्वमेवायं न संशयः सर्वदेवाग्र पूज्योऽयं शेषे त्वं च महेश्वरः। आदावन्ते भवानेव पूज्यो देवो महेश्वरः सर्वदेव गणस्याय मधिपो भुन्म महाभुज। भवतोऽपि गणाये तु तेषां प्यधीपो भव तस्माद् गणाधिपो स्त्वेष गजास्य त्वात् गजाननः। इन्द्रं जित्वा गजं हत्वा भग्नदन्तं शिरोयतः नन्दी चाद्भूतकर्मासौ ददौ तेनैकदन्तकः। हेरम्बैति नामास्य बीजरूपं सदास्तुः लम्बोदरस्तुन्दिलत्वा नाम्ना पुत्रोऽस्तु
शिव। अस्य स्मरणमात्रेण सर्वे विघ्ना भयं ययुः, विघ्नेशोय मतो नाम्ना तव पुत्रोस्तु शंकर। यात्रायां सत्क्रियारंभे यः स्मरेच्च गणाधिपं, तस्य यात्राफलं सिद्ध्ये दारब्धस्यान्तदर्शनम्। सर्वमङ्गलकार्येषु पूजनीयो गणाधिपः, गणेशे पूजिते देवा पूजिता कार्य साधका। इति श्री ब्रह्माकृतं श्रीगणेशस्तोत्रम् संपूर्णं। शंभो तवायं तनयस्त्वमेवायं न संशयः, सर्वदेवाग्र पूज्योऽयं शेषे त्वं च महेश्वरः। आदावन्ते भवानेव पूज्यो देवो महेश्वरः, सर्वदेव गणस्याय मधीपो भुन्म महाभुज। भवतोऽपि गणाये तु तेषां प्यधीपो भव, तस्माद् गणाधिपो स्त्वेष गजास्य त्वात् गजाननः। इन्द्रं जित्वा गजं हत्वा भग्नदन्तं शिरोयतः, नन्दी चाद्भूतकर्मासौ ददौ तेनैकदन्तकः। हेरम्बैति नामास्य बीजरूपं सदास्तुः, लम्बोदरस्तुन्दिलत्वा नाम्ना पुत्रोऽस्तु ते शिव। अस्य स्मरणमात्रेण सर्वे विघ्ना भयं ययुः, विघ्नेशोय मतो नाम्ना तव पुत्रोऽस्तु शंकर। यात्रायां सत्क्रियारंभे यः स्मरेच्च गणाधिपं, तस्य यात्राफलं सिद्ध्ये दारब्धस्यान्तदर्शनम्। सर्वमङ्गलकार्येषु पूजनीयो गणाधिपः,
नृपः गणेशे पूजिते देवा पूजिता कार्य साधका। शंभो तवायं तनयस्त्वमेवायं न संशयः सर्वदेवाग्र पूज्योऽयं शेषे त्वं च महेश्वरः। आदावन्ते भवानेव पूज्यो देवो महेश्वरः सर्वदेव गणस्याय मधिपो भुन्म महाभुज। भवतोऽपि गणाये तु तेषां प्यधीपो भव तस्माद् गणाधिपो स्त्वेष गजास्य त्वात् गजाननः। इन्द्रं जित्वा गजं हत्वा भग्नदन्तं शिरोयतः नन्दी चाद्भूतकर्मासौ ददौ तेनैकदन्तकः। हेरम्बैति नामास्य बीजरूपं सदास्तुः लम्बोदरस्तुन्दिलत्वा नाम्ना पुत्रोऽस्तु ते शिव। अस्य स्मरणमात्रेण सर्वे विघ्ना भयं ययुः विघ्नेशोय मतो नाम्ना तव पुत्रोऽस्तु शङ्कर। यात्रायां सत्क्रियारम्भे यः स्मरेत् च गणाधिपं तस्य यात्राफलं सिद्ध्ये दारब्धस्यान्तदर्शनम्। सर्वमङ्गलकार्येषु पूजनीयो गणाधिपः गणेशे पूजिते देवा पूजिता कार्य साधका। इति श्री ब्रह्माकृतं श्रीगणेशस्तोत्रम् सम्पूर्णम्। शंभो तवायं तनयस्त्वमेवायं न संशयः सर्वदेवाग्र पूज्योऽयं शेषे त्वं च महेश्वरः। आदावन्ते भवानेव पूज्यो देवो महेश्वरः सर्वदेव गणस्याय मधिपो भुन्म महाभुज।
पर्वतोपि गणयेतु तेषां प्यधीपो भव तस्माद् गणाधिपो स्त्वेष गजास्य त्वात् गजाननः। इन्द्रं जित्वा गजं हत्वा भग्नदन्तं शिरोयतः नन्दी चाद्भूतकर्मासौ ददौ तेनैकदन्तकः। हेरम्बैति नामास्य बीजरूपं सदास्तुः लम्बोदरस्तुन्दिलत्वा नाम्ना पुत्रोऽस्तु ते शिव। अस्य स्मरणमात्रेण सर्वे विघ्ना भयं ययुः विघ्नेशोय मतो नाम्ना तव पुत्रोऽस्तु शङ्कर। यात्रायां सत्क्रियारम्भे यः स्मरेच्च गणाधिपं तस्य यात्राफलं सिद्ध्यै दारब्धस्यान्तदर्शनम्। सर्वमङ्गलकार्येषु पूजनीयो गणाधिपः गणेशे पूजिते देवा पूजिता कार्य साधका। शम्भो तवायं तनयस्त्वमेवायं न संशयः सर्वदेवाग्र पूज्योऽयं शेषे त्वं च महेश्वरः। आदावन्ते भवानेव पूज्यो देवो महेश्वरः सर्वदेव गणस्याय मधिपो भुन्म महाभुज। भवतोऽपि गणायेतु तेषां प्यधीपो भव तस्माद् गणाधिपो स्त्वेष गजास्य त्वात् गजाननः। इन्द्रं जित्वा गजं हत्वा भग्नदन्तं शिरोयतः नन्दी चाद्भूतकर्मासौ ददौ तेनैकदन्तकः। हेरम्बैति नामास्य बीजरूपं सदास्तुः लम्बोदरस्तुन्दिलत्वा नाम्ना पुत्रोऽस्तु ते शिव। अस्य स्मरणमात्रेण सर्वे विघ्ना भयं ययुः विघ्नेशोय मतो नाम्ना तव पुत्रोऽस्तु
अस्तु शंकर। यात्रायां सत्क्रियारंभे यः स्मरेच्च गणाधिपं तस्य यात्राफलं सिद्ध्ये दारब्धस्यान्तदर्शनम्। सर्वमङ्गलकार्येषु पूजनीयो गणाधिपः गणेशे पूजिते देवा पूजिता कार्य साधका। इति श्री ब्रह्माकृतं श्रीगणेशस्तोत्रं संपूर्णं। त्वमेवायं न संशयः सर्वदेवाग्र पूज्योऽयं शेषे त्वं च महेश्वरः। आदावन्ते भवानेव पूज्यो देवो महेश्वरः सर्वदेव गणस्याय मधिपो भुन्म महाभुज। भवतोऽपि गणाये तु तेषां प्यधीपो भव तस्माद् गणाधिपो स्त्वेष गजास्य त्वात् गजाननः। इन्द्रं जित्वा गजं हत्वा भग्नदन्तं शिरोयतः नन्दी चाद्भूतकर्मासौ ददौ तेनैकदन्तकः। हेरम्बैति नामास्य बीजरूपं सदास्तुः लम्बोदरस्तुन्दिलत्वा नाम्ना पुत्रोऽस्तु ते शिव। अस्य स्मरणमात्रेण सर्वे विघ्ना भयं ययुः विघ्नेशोय मतो नाम्ना तव पुत्रोऽस्तु शंकर। यात्रायां सत्क्रियारंभे यः स्मरेच्च गणाधिपं तस्य यात्राफलं सिद्ध्ये दारब्धस्यान्तदर्शनम्। सर्वमङ्गलकार्येषु पूजनीयो गणाधिपः गणेशे पूजिते देवा पूजिता कार्य साधका। शंभो तवायं तनयस्त्वमेवायं
न संशयः सर्वदेवाग्र पूज्योऽयं शेषे त्वं च महेश्वरः आदावन्ते भवानेव पूज्यो देवो महेश्वरः सर्वदेव गणस्याय मधिपो भुन्म महाभुज भवतोऽपि गणाये तु तेषाम्प्यधिपो भव तस्माद्गणाधिपो स्त्वेष गजास्य त्वात् गजाननः इन्द्रं जित्वा गजं हत्वा भग्नदन्तं शिरोयतः नन्दी चाद्भूतकर्मासा ददौ तेनैकदन्तकः हेरम्बैति नामास्य बीजरूपं सदास्तुः लम्बोदरस्तुन्दिलत्वा नाम्ना पुत्रोऽस्तु ते शिव अस्य स्मरणमात्रेण सर्वे विघ्ना भयं ययुः विघ्नेशोय मतो नाम्ना तव पुत्रोऽस्तु शङ्कर यात्रायां सत्क्रियारम्भे यः स्मरेत् च गणाधिपं तस्य यात्राफलं सिद्ध्ये दारब्धस्यान्तदर्शनम् सर्वमङ्गलकार्येषु पूजनीयो गणाधिपः गणेशे पूजिते देवा पूजिता कार्य साधकाः इति श्री ब्रह्माकृतं श्रीगणेशस्तोत्रं सम्पूर्णं शम्भो तवायं तनयस्त्वमेवायं न संशयः सर्वदेवाग्र पूज्योऽयं शेषे त्वं च महेश्वरः आदावन्ते भवानेव पूज्यो देवो महेश्वरः सर्वदेव गणस्याय मधिपो भुन्म महाभुज भवतोऽपि गणाये तु तेषाम्प्यधिपो भव तस्माद्गणाधिपो स्त्वेष गजास्य त्वात् गजाननः
शूरं जित्वा गजं हत्वा भग्नदन्तं शिरोयतः नन्दी चाद्भूतकर्मासौ ददौ तेनैकदन्तकः। हेरम्बैति नामास्य बीजरूपं सदास्तुः लम्बोदरस्तुन्दिलत्वा नाम्ना पुत्रोऽस्तु ते शिव। अस्य स्मरणमात्रेण सर्वे विघ्ना भयं ययुः विघ्नेशोय मतो नाम्ना तव पुत्रोऽस्तु शङ्कर। यात्रायां सत्क्रियारम्भे यः स्मरेच्च गणाधिपं तस्य यात्राफलं सिद्ध्ये दारब्धस्यान्तदर्शनम्। सर्वमङ्गलकार्येषु पूजनीयो गणाधिपः गणेशे पूजिते देवा पूजिता कार्य साधकाः। शम्भो तवायं तनयस्त्वमेवायं न संशयः सर्वदेवाग्र पूज्योऽयं शेषे त्वं च महेश्वर। आदावन्ते भवानेव पूज्यो देवो महेश्वरः सर्वदेव गणस्याय मधिपो भुन्म महाभुज। भवतोऽपि गणाये तु तेषां प्यधीपो भव तस्माद्गणाधिपो स्त्वेष गजास्य त्वात् गजाननः। इन्द्रं जित्वा गजं हत्वा भग्नदन्तं शिरोयतः नन्दी चाद्भूतकर्मासौ ददौ तेनैकदन्तकः। हेरम्बैति नामास्य बीजरूपं सदास्तुः लम्बोदरस्तुन्दिलत्वा नाम्ना पुत्रोऽस्तु ते शिव। अस्य स्मरणमात्रेण सर्वे विघ्ना भयं ययुः विघ्नेशोय मतो नाम्ना तव पुत्रोऽस्तु शङ्कर। यात्रायां सत्क्रियारम्भे यः स्मरेच्च गणाधिपं तस्य यात्राफलं सिद्ध्ये दारब्ध
तस्यान्तदर्शनम्। सर्वमङ्गलकार्येषु पूजनीयो गणाधिपः गणेशे पूजिते देवा पूजिता कार्य साधकाः। इति श्री ब्रह्माकृतं श्रीगणेशस्तोत्रं सम्पूर्णं। शम्भो तवायं तनयस्त्वमेवायं न संशयः। सर्वदेवाग्रपूज्योऽयं शेषे त्वं च महेश्वरः। आदावन्ते भवानेव पूज्यो देवो महेश्वरः। सर्वदेव गणस्याय मधिपो भुन्म महाभुज। भवतोऽपि गणाये तु तेषाम्प्यधिपो भव। तस्माद्गणाधिपो स्त्वेष गजास्य त्वात् गजाननः। इन्द्रं जित्वा गजं हत्वा भग्नदन्तं शिरोयतः। नन्दी चाद्भूतकर्मासौ ददौ तेनैकदन्तकः। हेरम्बैति नामास्य बीजरूपं सदास्तुः। लम्बोदरस्तुन्दिलत्वा नाम्ना पुत्रोऽस्तु ते शिव। अस्य स्मरणमात्रेण सर्वे विघ्ना भयं ययुः। विघ्नेशोय मतो नाम्ना तव पुत्रोऽस्तु शङ्कर। यात्रायां सत्क्रियारम्भे यः स्मरेच्च गणाधिपं तस्य यात्राफलं सिद्ध्ये दारब्धस्यान्तदर्शनम्। सर्वमङ्गलकार्येषु पूजनीयो गणाधिपः गणेशे पूजिते देवा पूजिता कार्य साधकाः। शम्भो तवायं तनयस्त्वमेवायं न संशयः। सर्वदेवाग्रपूज्योऽयं शेषे त्वं च महेश्वरः। आदावन्ते भवानेव पूज्यो
सर्वदेव गणस्याय मधिपो भुन्म महाभुज। भवतोपि गणाये तु तेषाम्प्यधिपो भव, तस्माद् गणाधिपो स्त्वेष गजास्य त्वात् गजाननः। इन्द्रं जित्वा गजं हत्वा भग्नदन्तं शिरोयतः, नन्दी चाद्भूतकर्मासौ ददौ तेनैकदन्तकः। हेरम्बैति नामास्य बीजरूपं सदास्तुः, लम्बोदरस्तुन्दिलत्वा नाम्ना पुत्रोऽस्तु ते शिव। अस्य स्मरणमात्रेण सर्वे विघ्ना भयं ययुः, विघ्नेशोय मतो नाम्ना तव पुत्रोऽस्तु शङ्कर। यात्रायां सत्क्रियारम्भे यः स्मरेच्च गणाधिपं तस्य यात्राफलं सिद्ध्ये दारब्धस्यान्तदर्शनम्। सर्वमङ्गलकार्येषु पूजनीयो गणाधिपः, गणेशे पूजिते देवा पूजिता कार्य साधका। इति श्री ब्रह्माकृतं श्रीगणेशस्तोत्रं सम्पूर्णं। शम्भो तवायं तनयस्त्वमेवायं न संशयः, सर्वदेवाग्रपूज्योऽयं शेषे त्वं च महेश्वरः। आदावन्ते भवानेव पूज्यो देवो महेश्वरः, सर्वदेव गणस्याय मधिपो भुन्म महाभुज। भवतोऽपि गणाये तु तेषाम्प्यधिपो भव, तस्माद् गणाधिपो स्त्वेष गजास्य त्वात् गजाननः। इन्द्रं जित्वा गजं हत्वा भग्नदन्तं शिरोयतः, नन्दी चाद्भूतकर्मासौ ददौ तेनैकदन्तकः।